सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। त्रयोदशे अध्याये त्रयोदशः श्लोकः। सर्वतः पाणिपादं तत्सर्वतोक्षिशिरोमुखं सर्वेश्वरं सदा तुष्टं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। पूर्वम् अस्य श्लोकस्य व्याख्यानं किञ्चिदिव आरब्धमासीत्। तस्यैव अनुवर्तनभागः अयम्। मध्ये यन्त्रदोषस्य कारणात् त्रुटितमासीत्, तदनुवर्तयामः। तत् जीवतत्त्वं क्षेत्रज्ञतत्त्वं सर्वतः पाणिपादं, सर्वतः अक्षिः, सर्वतः शिरः, सर्वतः मुखम्। यथा परमपुरुषः सहस्राक्षः सहस्रपात्, तथा अयं जीवोऽपि सर्वमुखः, सर्वचक्षुः, सर्वशिरः। न केवलं तावदेव सर्वतः पाणिपादं। जीवः सर्वतः पाणिपादः। स्वस्वरूपेण रूपेण अवतिष्ठते, परमपुरुषसमानः भवति। अतः एतादृश गुणयोगित्वम् एतस्मिन् जीवे प्रत्यगात्मनि क्षेत्रज्ञे। यतोहि प्रपञ्चं जानाति, क्षेत्रं जानाति इति खलु क्षेत्रज्ञः। निखिलं क्षेत्रं प्रकृतितत्त्वं प्रपञ्चतत्त्वं परमात्मात्मकत्वेन रूपेण जानाति, सर्वं भगवन्मयत्वेन रूपेण अवजानाति। अतः भगवत् साक्षात्कार अर्हः अयं। भगवन्तम् अत्रैव साक्षात्करोति। अतः भगवत् सदृशः अपि अयं भवति। यत्र संकल्पं करोति तत्र गन्तुम् अर्हति। यद् ज्ञातुमिच्छति तद् अवजानाति। अतः सर्वतोक्षिशिरोमुखं, सर्वतः श्रुतिमत्, सर्वतः तत्कृते श्रुतिः नाम श्रोत्रं। शिरः अपि सर्वतः भवति, मुखमपि सर्वतः, श्रोत्रमपि सर्वतः। न केवलं तावदेव सर्वम् आवृत्य तिष्ठति। सर्वत्रापि व्याप्य भवति इत्यर्थः। सर्वम् आच्छाद्य तिष्ठति इत्यर्थः। सर्वविषयकज्ञानवान्, अतः सर्वम् आच्छाद्य तिष्ठति। परिशुद्ध जीवस्वरूपस्य कृते, परिशुद्धस्य प्रत्यगात्मनः कृते सर्वं भगवदात्मकत्वेन रूपेण स्पष्टरूपेण साक्षात्कारयोग्यं, सर्वम् अवगतम्। सर्वत्रापि यथा परमपुरुषः व्याप्य भवति, तथा एषः जीवः अपि भगवदात्मकत्वेन रूपेण सर्वम् अवजानाति। एकमपि एतादृशं तत्त्वं नास्ति यत्
एषः प्रत्यगात्मतत्त्वविशेषः न अवजानाति, अतः सर्वम् आवृत्य तिष्ठति। वस्तुतः परमपुरुषस्वरूपमिदं, तत्तादृशं परमपुरुषस्वरूपं एतस्मिन् भवति, तत्समानगुणकत्वं येषः अवाप्नोति मुक्तः जीवः परिशुद्धात्मस्वरूपरूपेण विद्यमानः। सर्वतः पाणिपादं तत् भाष्यं परिशुद्धात्मस्वरूपं सर्वतः पाणिपादकार्यशक्तं। परिशुद्धात्मस्वरूपं यत्र क्वापि यत्किमपि कार्यं साधयितुम् अर्हं भवति, योग्यं भवति। पाणिना पादेन च यत् कार्यं साधनीयं तत् कार्यं परिशुद्धात्मस्वरूपं साधयितुं शक्तं। सत्यम्। उत्तमाः योग्याः परमपुरुषसाक्षात्कारशीलाः मुमुक्षवः साधवः परमपुरुषैकाग्रचित्ताः कमपि कार्यमपि साधयितुं शक्ताः भवन्ति। सामान्यपुरुषेण अशक्तमपि एते साधवः साधयन्ति। परमहंसाः परिव्राजकाः एते मुमुक्षवः साधयितुं शक्नुवन्ति। यत् मुमुक्षवः अतः किमपि कार्यं साधयितुं शक्नुवन्ति। इतः तत्र गन्तव्यमेव न, गत्वा यत् साधनीयं तद् इतः एव साधयन्ति। सामान्यरूपेण मुमुक्षुस्थाने विद्यमानाः एव एतादृशं साधयितुं शक्ताः चेत् साक्षात् परिशुद्धात्मा प्रत्यगात्मा मुक्तः किं वा न साधयति। परमपुरुषस्य अनुग्रहेण परमपुरुषात्मकत्वं सर्वं सम्यक् अवजानाति इति कृत्वैव सः सर्वतः सर्वं साधयति। तथा सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमत् सर्वतः चक्षुरादिककार्यकृत्। चक्षुषा यत् तत्र अत्र कुत्रापि अन्यत्र विद्यमानम् अवगन्तव्यं तदितः एव तद् अवगन्तुं शक्नुवन्ति, साक्षात् कर्तुं शक्नुवन्ति। इन्द्रियाधीनदर्शनमित्येव न, इन्द्रियाधीनदर्शनं यदस्ति तद्दर्शनं एतेषां कृते मुक्तानां कृते मुक्तस्वरूपस्य एतादृश प्रत्यगात्मस्वरूपस्य कृते सर्वं साक्षात्कृतं भवति। नाम तादृशकार्यं कर्तुं शक्तमिदम् इत्यर्थः। कार्यकृत् चक्षुरादिकार्यकृत् सर्वतः चक्षुः श्रोत्रम् इत्यादि इन्द्रियेण यत् साधनीयं तत् सर्वं कर्तुं शक्तं भवति। इदं क्षेत्रज्ञतत्वं जीवतत्वं परिशुद्धात्मतत्वं। कथं परमपुरुषस्य कृते श्रुतिर्वक्ति खलु। अपाणिपादो उद्धरन्ति आचार्याः श्रुतिवाक्यम्। अपाणिपादो जवनो गृहीता पश्यत्यचक्षुः सशृणोत्यकर्णः। श्वेताश्वतरोपनिषदि सः परमात्मा परं ब्रह्म परमपुरुषः अकर्णः शृणोति, अचक्षुः पश्यति, अपाणिपादः जवनः भवति, वेगेन गच्छति। वेगेन पाणिपाद विशिष्टः यद् गच्छति तत्पूर्वमेव एषः
तत्र प्राप्तः भवति तत्रैव भवति। अपाणिपादः एव एषः गृह्णाति स्वीकरोति। अपाणिः गृहीता भवति, अपादः जवनः भवति परमात्मा। तदुपासकः तत्समानगुणको भूत्वा तत्स्वरूपः एव एषः भवति मुक्तात्मा, परिशुद्धात्मा। अतः परिशुद्धात्मनः अस्य क्षेत्रज्ञस्य इदं स्वरूपम्, एतद्गुणकः सः, एतल्लक्षणः इत्यर्थः। इति परस्य ब्रह्मणः अपाणिपादस्यापि सर्वतः पाणिपादादिकार्यकर्तृत्वं श्रूयते। परस्य ब्रह्मणः श्रूयते तद् प्रत्यगात्मनः अपि, प्रत्यगात्मनः अपि परिशुद्धस्य तत्साम्यापत्या तत्समानो भवति खलु। साम्यता एवं इन्द्रियाधीन दर्शनं यदासीत् तदिदानीं नापेक्षितम्। इंद्रिय अनधीन दर्शनः, चक्षुरनधीन दर्शनः, श्रोत्रानधीन श्रवणः, पाण्यनधीन ग्रहीता, पादानधीन जवनः, एषः अपि भवति परिशुद्धात्मा। तत्साम्यापत्या सर्वतः पाणिपादादिकार्यकर्तृत्वं, सर्वतः पाणिपादादिकार्यकर्तृत्वं परमपुरुषस्य यथा तथा। पाणिपादादिकम् अपेक्षितमेव नास्ति। पाणिपादादिना यत् सम्पादनीयं तत् सम्पादितं भवति। यत्र क्वापि गत्वा यत् गत्वा यत् साधनीयं तदेषः गत्वा साधयितुं समर्थो भवति। परमपुरुषस्य कृते पाणिपादादीनाम् आवश्यकता एव नास्ति इत्युक्तम्। अस्य कृते पाणिपादादिकं सर्वत्र भवति। चक्षुराद्यनधीनद्रष्टा परमपुरुषः, एतस्य तु चक्षुरादिकं यत्र क्वापि इच्छति तत्र भवति। इन्द्रिय अधीनं दर्शनम् अपेक्षितं चेदपि तदपि एषः साधयितुं समर्थः। एवं रूपेण एतदीयं स्वरूपं, जीवात्मतत्त्वस्य स्वरूपं, पाणिपादादि कार्यकर्तृत्वमपि यत् श्रुतिसिद्धं तदेव साम्यापत्या एतत् कृते अपि भवति। कदा? यदा अयं परिशुद्धः भवति, बन्धाद् विमुक्तः, संसारबन्धात् पूर्णरूपेण तिरस्कृतः, बन्धः एव न भवति, आवेगः नास्ति, तदानीं भवितुमर्हति। तदा विद्वान् पुण्यपापे विधूय निरञ्जनः परमं साम्यमुपैति। अंजनरहितः दोषरहितः एषः परमपुरुषस्य साम्यम् उपैति, प्राप्नोति। कदा? तदा यदा एषः विद्वान् भवति तदा। वेत्ति इति वित्, वेदनं ज्ञानं परमपुरुषविषयकं स्पष्टप्रतिपत्तिविशेषादिकं यदा भवति, परमपुरुषस्य साक्षात्कारः यदा भवति, सद्विद्योपासकस्य कृते परमपुरुषस्य साक्षात्कारः यदा स्वत एव भवति तदानीं पुण्यपापैः विधूय, पुण्यमपि नास्ति पापमपि नास्ति, यतः कर्मबन्धो नास्ति, पूर्णरूपेण विशेषेण धौतः शुद्धिः, विशेषेण शुद्धः, अतः अंजनरहितः, अतएव हेतोः परमपुरुषसमानः भवति।
परमपुरुषसमानगुणकः भवति, नाम सर्वतः पाणिपादादिकम् अवाप्नोति इत्यर्थः। तत्सदृश सर्वज्ञत्वादिकम् एतस्मिन्नपि मुक्तात्मनि विजृम्भते। परमपुरुषसमानो भवति इत्येतदेव अत्र सर्वतः पाणिपादोरु सर्वतः पाणिपादम् इत्यादिना उपपादितम्। परिशुद्धात्मस्वरूपमिदम्। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः। अत्रैव पूर्वं एतादृशं ज्ञानम् अवाप्य प्राप्य मम साधर्म्यमागताः, मम समानधर्मकत्वं प्राप्ताः। यथा अहं सत्यसङ्कल्पः तथा एषोऽपि सत्यसङ्कल्पः, यथा अहं सर्वज्ञः तथा एषोऽपि सर्वज्ञः, यथा अहं कल्मषरहितः तथा एतेऽपि निर्धूतकल्मषाः, यथा अहं यत्र क्वापि सञ्चरितुं शक्तः तथा एतेऽपि सञ्चरितुं शक्ताः, यथा मम गमनेन मत्कृते विकारसंस्पर्शो न भवति तथा एतेषां गमनेन एतेषां कृतेपि विकारसंस्पर्शो न भवति। अत एव सिद्धान्ते मुक्तात्मानः अपि शिष्यप्रशिष्यादि विषयेषु विद्यमानकृपाविशेषेण पुनरपि परमपुरुष आदेशेन उर्व्याम् अवतीर्य अस्माभिः सहैव भूत्वा अस्मान् उद्धर्तुं युक्ताः अस्माभिः सहैव भवन्ति, परन्तु अस्मासु विद्यमानदोषैः ते आचार्यादयः सम्पृक्ताः न भवन्ति। परमपुरुष आदेशेन परमपुरुषस्य संकल्पेन एते जीवानाम् उद्धारार्थमेव आचार्यादिरूपेण भूमौ अवतारादिकमवाप्य परमपुरुषसदृशाः अवतारादिकमवाप्य समागत्य सहैव भवन्ति, दोषैः सम्पृक्ताः न भवन्ति। दोषदर्शनमपि कर्तुं न वयं शक्ताः, यथा परमपुरुषे न शक्ताः तथा न वर्तते। अतः एवम् इदं ज्ञानमुपाश्रित्य मम साधर्म्यं मम समानधर्मम् अवाप्ताः इति च वक्ष्यते अग्रिमे एव अध्याये। इदानीमेव मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये नित्यः ते। अतः पुनः सृष्टिर्भवति चेदपि एतेषां सृष्टिर्न भवति, लयो भवति चेदपि एतेषां लयः न भवति, यतोहि एते पूर्वमेव परमपुरुषे पूर्णरूपेण लीनाः कारणस्वरूपेणैव भवन्ति, परमपुरुषे एव वर्तन्ते। अतः पुनर्लयो नास्ति, लीना मुक्ता। लोके सर्वमावृत्य तिष्ठति, सर्वत्रापि व्याप्य भवन्ति परमपुरुषसदादृश्यम्। लोके यद्वस्तुजातं वर्तते तत्सर्वं व्याप्य तिष्ठति। परिशुद्धस्वरूपं देशादिपरिच्छेदरहिततया सर्वगतम् इत्यर्थः। यद्यपि अयं जीवः अणुस्वरूपः, तथापि एतस्य जीवस्य अणुस्वरूपस्य कृते सर्वत्र व्याप्तिरस्ति। स्वकीयेन धर्मभूतज्ञानेन सर्वमावृत्य तिष्ठति, अतः सर्वं जानाति।
लोकांतरे देशांतरे स्थलांतरे परोक्षे यत्किमपि भवति चेदपि एते परिशुद्धाः मुक्ताः परमपुरुषतुल्याः सर्वं जानन्ति। अतः तेषां कृते इयत्ता परिमितिः नास्ति, अपरिच्छिन्नाः। देशपरिच्छेदोऽपि नास्ति, कालपरिच्छेदोऽपि नास्ति। एतावत् कालपर्यन्तमेव एते अवजानन्ति इत्यपि न, सर्वदा सार्वकालिकरूपेण सर्वं जानन्ति इत्यर्थः। अतः सर्वज्ञाः इत्यर्थः, परमपुरुषसमानाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वेश्वरं सर्वतः श्रुतिमनः सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। तदेव अनुवर्तयति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितं असक्तं सर्वभृत्यैव निर्गुणं गुणभोक्तृ च। सर्वैः इन्द्रियगुणैः आसमन्तात् भासः ज्ञानविशेषः। इन्द्रियस्य यः आभासः वर्तते आसमन्तात् भासः इन्द्रियाणां वृत्तिः तेनैव सर्वं जानन्ति। एतादृशस्य भौतिकस्य पाञ्चभौतिकस्य इन्द्रियविशेषस्य अपेक्षा नास्ति। इन्द्रियाणां वृत्त्या एव सर्वं जानन्ति। अतः इन्द्रियविवर्जिताः। भौतिकम् एतादृशं चक्षुः नासिका श्रोत्रम् इत्यादि रूपेण इन्द्रियस्य अपेक्षा न भवति। इन्द्रियाधीनदर्शनादिकं निखिलमपि केवलं बन्धकाले एव, संसारमण्डले एव। इन्द्रियाधीनदर्शनं न भवति इति कृत्वा अन्यदपि एकम् उपनेत्रादिकं योजनीयम् एतत् सर्वमत्र। तत्तु इन्द्रिय अनधीनं दर्शनं, चक्षुरनधीनं दर्शनं, श्रोत्र अनधीनं श्रवणं, घ्राण अनधीनम् आघ्राणं, जिह्वेन्द्रिय भौतिकम् एतादृश जिह्वेन्द्रिय अनधीनं माधुर्यादि रस अनुभवः। अतः सर्वेन्द्रियविवर्जितम् सर्वैः इन्द्रियवृत्तिभिः एव सर्वं जानाति। अतः भौतिकेन्द्रियविवर्जितम्। सक्तिः रतिः न सक्तिः असक्तिः। अरतिः इति पूर्वं यदुक्तं तदेव। नाम एकैकस्यापि इन्द्रियस्य या सक्तिः भवति, रतिः भवति। चक्षुः द्रष्टुमिच्छति, श्रोत्रं श्रोतुमिच्छति, जिह्वा चापल्यं किञ्चित् मधुरादिकं चञ्चलं भूत्वा रुचिकरं पदार्थादिकं रसमयं पदार्थादिकं सर्वं किञ्चिदिव अनुभोक्तुम् इच्छति इत्यादिकं भवति खलु। तत्सर्वम् एतत् कृते नास्ति, असक्तम्। इन्द्रियादिना सक्तं न भवति। एवं सर्वभृत् सर्वस्यापि धारणं करोति। सर्वस्यापि यस्य कस्यापि सर्वस्यापि धारणं करोति।
निर्गुणं गुणभोक्तृ च। निर्गुणं गुणरहितं निर्गतः गुणः यस्मात् सः निर्गुणः। स्वभावतः तेषु सत्त्वरजस्तमोमयादि गुणादिकं नास्ति। एवं सत्त्वरजस्तमो रूपेण विद्यमानानां गुणानां भोगेऽपि समर्थमिदं। गुणानां भोगसमर्थञ्च परस्पर विरुद्ध गुण विशिष्टम इदं भवति। यथा परमपुरुषः तथा तत्समानः खलु। अतः परिशुद्धात्मरूपेण विद्यमानस्य तस्य क्षेत्रज्ञस्य स्वरूपमिदं। भगवदात्मकत्वेन रूपेण क्षेत्रस्य प्रपंचस्य ज्ञानं यस्य वर्तते सः क्षेत्रज्ञः सः परिशुद्धात्मा तत्कृते विद्यमानं स्वरूपमिदं। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियगुणैः आभासः यस्य तत् सर्वेन्द्रियगुणाभासम्। इन्द्रियगुणैः एव आभासः भवति। इन्द्रियाणां स्थितिः अपेक्षिता इति न। इन्द्रियगुणाः इति चेत् इन्द्रियवृत्तयः इन्द्रियवृत्तिभिः अपि विषयान् ज्ञातुं समर्थाः। प्रत्येकस्य जीवतत्त्वस्य कृते इन्द्रियादिकम् अपेक्षितम्। एतादृशं भौतिकम् इन्द्रियादिकम् अत्र प्रकृतिमण्डले विषयादि भोगार्थम् अपेक्षितं भवति। प्रकृतिमण्डला निर्गतस्य मुक्तस्य कृते एतादृशं भौतिकम् इन्द्रियादिकं न अपेक्षितं। केवलैः इन्द्रियवृत्तिभिः एव इन्द्रिय आभासैः एव सर्वान् विषयान् ग्रहीतुं समर्थः। अतः सर्वेन्द्रियगुणैः वृत्तिभिः काशते। स्वभावतः सर्वेन्द्रियविवर्जितं विनैव सर्वेन्द्रियवृत्तिभिः यत् स्वत एव सर्वं जानाति। इन्द्रियवृत्त्यादीनाम् अपेक्षां विहैव स्वभावतः एव सर्वं जानाति। अतः इन्द्रियविवर्जितः अपि इन्द्रियगुणैः विशिष्टः इन्द्रियविवर्जितः अपि एषः जीवः परिशुद्धात्मा प्रत्यगात्मा। असक्तं सर्वभृत्यैव स्वभावादेव देवादिदेहसङ्गरहितं। शक्तिः संगः नास्ति। शरीरे शक्तिः अत्रैव भवति। इतः निर्गमनं चेत् मुक्तः चेत् तदानीं शक्तिः न भवति। कुत्र शक्तिः नास्ति? एतेषु देहेषु। केषु देहेषु? देवतिर्यं मनुष्यस्थावरादिदेहेषु इत्यर्थः। एतेषु देहेषु शक्तिः संगः न, तदेव असक्तं संगरहितं। स्वभावतः एव परिशुद्धात्मनः परिशुद्धात्मा यो वर्तते तत्कृते देवतिर्यं मनुष्य स्थावर रूपेण विद्यमानेषु शरीरेषु संगो नास्ति। संगरहितं सर्वभृत् च देवादि सर्वदेह भरण समर्थमपि। सर्वेषां देहानां भरणं धारणमपि कर्तुं एतत् जीवतत्त्वं समर्थं भवति इत्यर्थः। कथं? स एकधा भवति द्विधा त्रिधा भवति पंचधा। छान्दोग्योपनिषद्। सः स्वयं एक एव द्विधा भवति, द्विधा बहुधा भवति। भिन्न भिन्न शरीरादिकमपि स्वरूपादिकमपि अवाप्य यत्किमपि कर्तुं समर्थः।
यथा परमपुरुषः स्वयं एकः एव बहुरूपधारी भवितुमर्हति, बहूनां कृते एकस्मिन्नेव काले बहु स्वरूपेण स्वीयं साक्षात्कारं कर्तुं यच्छति, दातुं यच्छति, अनुग्रहीतुं शक्तो भवति, तथा एषः स्वीयं बहुस्वरूपमपि अवाप्य तत्तत् कार्यं संसाध्य साक्षात्कारं दातुं यच्छति, समर्थो भवति। सामान्यरूपेणैव भगवद् उपासकाः साधवः भगवत् तत्व विलासे निमग्नाः एकत्रैव भूत्वा एकशरीराः एव भूत्वा बहुभिः शरीरैः साधनीयमपि तत्रैव संसाध्य दर्शयन्ति। भक्तास्तु अनुचरास्तु आश्चर्येण एतत् पश्यन्तो भवति, कथमयम् एकाकी एतावत् संसाधयितुं शक्तः अभवत्। आश्चर्यवत् एते सर्वेपि पश्यन्ति, सर्वेपि अनुचराः पश्यन्ति, अतः एव तदधीनाः भवन्ति, तद्भक्ताः भवन्ति। एतादृशं सर्वसामान्यमपि कार्यं लोके अत्रैव अस्माभिः सहैव भूत्वापि आचार्यप्रभृतयः, गुरुप्रभृतयः, ज्येष्ठाः साधवः, तपस्विनः, भगवति रताः भक्ताः साधयितुं समर्थाः। तद्वयम् अत्रैव पश्यामः। कथमयम् एकाकी केवलं कथावार्तादिना एतावत् साधयितुं शक्तः अभवत्। केवलं कथावार्तादिना इति तु न, भगवती या समर्पणचित्तता वर्तते, तत् समर्पणचित्तं यदस्ति तद्वारा एषः तत्सर्वं साधितवान्। स्वयं भगवदर्पितः, स्वसमीपे किमपि नास्ति, सर्वं भगवत्स्वरूपं, भगवदीयं, भगवदायत्तम् इति मत्वा भगवत्सेवारूपेण सर्वं साधयितुं समर्थो भवति। अधिकादधिकम् एकाकी सर्वं कृत्वा दर्शयति, जगति आदर्शप्रायो भवति। सर्वेपि भक्ताः अनुचराः एनम् आश्चर्यवत् पश्यन्तः बहुकालपर्यन्तं तदीयम् आदर्शादिकमेव वारं वारं गाथारूपेण अनुस्मरणादिकं कुर्वन्तः तदीयम् आदर्शम् उपादाय लोके जाग्रताः भूत्वा, परमपुरुष अधीनाः भूत्वा, भगवद्भक्ताः भूत्वा अग्रे सर्तुं प्रभवन्ति। एवम् अस्मिन्नेव लोके परिव्राजकानां साधूनां सविदे तत्तादृशं सामर्थ्यं। साक्षात् मुक्त एव परिशुद्धात्मा यदि चेत् तदीया स्थितिः का वा न स्यात्। पूर्णरूपेण भगवत् समानः एव भवति, तदेव अत्र उपपादयति। इंद्रिय विवर्जितं दर्शनम्, इंद्रिय वृत्त्या एव सर्वम् अवगच्छति। एतादृशेषु शरीरादिषु आसक्तिः नास्ति, शरीरे एव संगः नास्ति चेत् शरीर संबंधी पत्नी पुत्रादिषु
आश्रमादिषु गृहादिषु नगरादिषु कुत्रापि तत्कृते रतिरेव न भवति, संगः एव न भवति। गृहे वा भवति, आश्रमे भवति, ग्रामे भवति, तथापि तेन सह तत्कृते संगो नास्ति, सक्तिः नास्ति, अनुरागः नास्ति। लौकिक प्रपंचे रागः अनुरागः नास्ति, सर्वोऽपि अनुरागः पूर्णरूपेण परमात्मनि वर्तते। अतः परमात्मानमेव सर्वदा अनुध्यानं कुर्वन् एषः सद्विद्योपासकः परमपुरुषसदृशं कार्यं साधयितुं समर्थो भवति। तत्सदृशो तद्गुणको तत्समानो भूत्वा तदेव अयं वदति। साक्षात् परमात्मा एव वदति, इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः, मम समानधर्माः भवन्ति एते, समानधर्मकत्वम् अवाप्य विराजन्ते। एवं रूपेण असक्ताः देवादिदेहसङ्गः नास्ति, परन्तु देवादीनां भरणं कुर्वन्ति। देवतिर्यं मनुष्यस्थावररूपेण विद्यमानानां बहूनां भारं वहन्ति, बहूनां समेषां पथप्रदर्शकाः मार्गदर्शनं कुर्वन्ति इत्यर्थः। मार्गदर्शनं कुर्वन्तः अस्मद्भारं वहन्ति ते मुक्ताः, अस्मद्भारं वहन्ति ते स्वस्वरूपेण विद्यमानाः इत्यर्थः। देवादि देह संगरहितं सर्वभृत् च असक्तं सर्वभृच्चैव। देहादिषु संगो नास्ति, परन्तु देवादीनां शरीराणां भरणं करोति। देवादि सर्वदेह भरण समर्थञ्च सर्वभृच्चैव। स एकधा भवति, द्विधा भवति, त्रिधा भवति इत्यादि श्रुतेः। सर्वशरीर धारणं कर्तुं समर्थः। सर्वशरीरं भिन्न भिन्न शरीरं धृत्वा तत्तत् देहादिषु विद्यमानानां बन्धितानां बद्धानां भरणमपि करोति एषः, धारणमपि करोति, मार्गदर्शनमपि करोति, तेषाम् उद्धरणमपि करोति इत्यर्थः। अत एव निर्गुणः स्वभावतः सत्त्वादिगुणरहितः, गुणभोक्तृ च सत्त्वरजस्तमोरूपेण विद्यमानानां गुणानां भोगसमर्थं च इदं भवति। तत् सामर्थ्यमपि अस्ति, परन्तु तैः गुणैः सक्तं न भवति। तदाधारेण तमो भूयिष्ठः रजो भूयिष्ठो वा भूत्वा संसारमण्डले युक्तः न भवति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानामचरञ्चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत्। पुनस्तदेव अनुवर्तयति। भूतानां बहिः अन्तश्च भवति।
अंतर्बहिश्च व्याप्य तिष्ठति इत्यर्थः। अचरं चरमेव च, चररूपेणापि भवति अचररूपेणापि भवति, नाम स्थावररूपेणापि भवति जङ्गमरूपेणापि भवति। परमसूक्ष्मः अयं जीवः, अतः अविज्ञेयः। सूक्ष्मत्वात् तत् अविज्ञेयम्। अहम् इत्येवं रूपेण एकः जीवः एकस्मिन् वर्तते इति अवगमनं न शक्यम्। इदं शरीरमेव अहम् इति विजानीमः। शरीरात् भिन्नं बुद्धिमेव वा मनः एव वा प्राणाः एव वा अहम् इत्येवं रूपेण, चित्तमेव वा अहम् इत्येवं रूपेण विभावयामः। अहंकारं वा अहम् इति विजानीमः। अतिसूक्ष्मत्वात् इदम् अहम् इत्यनेन ज्ञायमानं यत् तत्त्वं वर्तते तत् किं देहः उत मनः प्राणाः अथवा इन्द्रियाणि एतेभ्यः परम् अहंकारः अथवा चित्तम् अथवा बुद्धिः किमिति न ज्ञायते। सर्वथा विप्रतिपत्तिः एव, संशयः एव। किमिदं तत्त्वम् इति पृथग्रूपेण एतेभ्यः चित्त अहंकार मन इन्द्रियादिभ्यः अपि अत्यन्तं सूक्ष्मत्वात् एतत् तत्त्वम् आत्मतत्त्वं प्रत्यगात्मतत्त्वम् इत्थम् इत्येवं रूपेण अवगन्तुं शक्यं नास्ति। यथा परमपुरुषतत्त्वं सर्वत्र व्याप्य वर्तते चेदपि, विष्णुरूपेण वर्तते चेदपि अतिसूक्ष्मत्वात् अवगन्तुं न शक्तं, तथा इदं प्रत्यगात्मस्वरूपमपि अतिसूक्ष्मत्वात् अविज्ञेयम्। परमात्मतत्त्वं तु जीवतत्त्वापेक्षयापि अतिसूक्ष्मम्, अतः सर्वथा विज्ञेयं न भवति। इदमपि जीवतत्त्वं तत्सदृशम् अतिसूक्ष्मम्, अतः विज्ञातुं शक्तं नास्ति। परमसूक्ष्मत्वात् अविज्ञेयम्। सूक्ष्मत्वात् तत् परिशुद्धात्मस्वरूपम् अविज्ञेयं, विज्ञातुं शक्तं नास्ति। सः तत् दूरस्थम् अन्तिके च, अतिसूक्ष्मं गृहीतुमेव शक्तं नास्ति। तद्विषये प्रयत्नः एव न भवति, कथम् अवगन्तुं शक्नोति? तेषां कृते अतिदूरे एव भवति। ये परं संसारलोके एव पूर्णरूपेण भोगिनः, तेषां कृते तु जीवतत्त्वं कदापि हस्तगतमेव न भवति, अवगतमेव न भवति। यतोहि ते देहमेव आत्मा इत्येवं रूपेण मन्यमानाः अत्रैव लीनः। तेषां कृते तु तत् जीवतत्त्वं परिशुद्धात्मस्वरूपं दूरस्थम्, दूरस्थं, परन्तु तत् कुत्र अस्ति? अत्रैव अस्ति, अन्तिके च तत्, अत्यन्तं समीपे अत्रैव वर्तते। यथा भगवत्तत्त्वं सर्वव्याप्तत्वात् अस्मिन्नपि व्याप्तम् अतिसूक्ष्मे जीवात्मनि अपि व्याप्य वर्तते, सर्वस्यापि नियामकरूपेण वर्तते, अन्तिके एव वर्तते। परन्तु परमात्मानम् अन्विषन्तः अत्र तत्र अन्यत्र सर्वत्रापि अटन्ति, तत् तेषां कृते प्राप्यं न भवति। तदुपासकानां कृते तु अत्रैव वर्तते, समीपे एव वर्तते। ये जानन्ति तेषां कृते सर्वं समीपे, ये न जानन्ति तेषां कृते सर्वं समीपे अस्ति चेदपि अतिदूरस्थम्।
न प्राप्तं। कदाचित् वयं लघु लघु वस्तुआदिकं किमपि अत्रैव संस्थाप्य सर्वत्र अन्विषामः। यत्र आसीत् तत्रापि अन्वेषणं कुर्मः, तत्रापि पश्यामः, परन्तु तत् उपलब्धमेव न भवति। एवं परमात्मतत्त्वम् अत्रैव अस्ति, तथापि अस्मत्कृते उपलब्धं न भवति। तीर्थयात्रादिकं क्षेत्रादिकं मन्दिरादिकं बहु कथावार्तादिकं पुराणादि दर्शनादिकं वेदेतिहासादि पठनादिकं सर्वं कुर्मः चेदपि उपासकः नास्ति चेत् तत्कृते प्राप्तमेव न भवति। अस्मत्कृते प्राप्तं न भवति। यतोहि यत्र क्वापि अन्वेषणं कुर्मः, यत्र आलोकनीयं तत्रैव आलोकनं न कुर्मः। समीपे एव विद्यमानं नावगन्तुं प्रभवामः। अतः सूक्ष्मत्वात् तत् अविज्ञेयं न विज्ञेयं। तत् दूरस्थम् अन्तिके च वर्तते। पृथिव्यादीनि भूतानि परित्यज्य अशरीरः बहिः वर्तते। बहिरन्तश्च भूतानि। वयं चिन्तयामः आत्मानः अत्रैव वर्तन्ते, न, परिशुद्धात्मानः अत्र न भवन्ति। केवलं बन्धयुक्ताः बद्धाः ये वर्तन्ते ते एव अत्रैव अटन्ति। मुक्तास्तु निर्गच्छन्ति। पृथिव्यादीनि भूतानि पांचभौतिकम् इदं प्रकृतिमण्डलं परित्यज्यैव निर्गच्छन्ति। परित्यज्य अशरीरः बहिः वर्तते, शरीररहितः। एतादृश पांचभौतिकदेहादिरहितः सूक्ष्म शरीरः निर्गच्छति। तेषाम् अन्तश्च वर्तते। एतेषां भूतानां पृथिव्यादिभूतानाम् अन्तः अपि भवति। अत्रापि भवति तत्रापि भवति इत्यर्थः। अत्र भवति चेदपि पांचभौतिकप्रपञ्चेन लिप्तः न भवति, परिशुद्धात्मा। यः पारङ्गतः तत्कृते लौकिकप्रपञ्चः बन्धाय न भवति। नाम यः विवेकी तत्कृते भोगमण्टपः भोगाय न भवति। भोगलोकः भोगाय, लौकिकः भोगलोकः भोगाय न भवति, लिप्तो न भवति इत्यर्थः। लेपः न भवति। अतः जक्षन् क्रीडन् रममाणः यत्र क्वापि गन्तुं शक्नोति, एषः मुक्तः। बद्धः न गन्तुं पारयति, यतोहि तत्र बन्धितः। लोके सर्वत्रापि वयं बालान् न प्रेषयामः। तत्र आकृष्टो भूत्वा कदाचित् पतितो भवति चेत्, अतः भोगलोकेषु तान् प्रेषयितुं बहु विचारं कुर्वन्ति। इदानीं चलति खलु, भारतीयाः वयं सर्वत्रापि एतादृशम् अनुभवं प्राप्नुमः। गृहे विद्यमानान् बालान् अध्ययनादिप्रसङ्गेन विदेशादिप्रेषणे अधिकादधिकं चिन्तनं पोषकाणां कृते। तत्र प्रेषयामः। अत्र तु अस्माकं तु पूर्णरूपेण आज्ञापरिपालनादिकमस्ति। तत्र गच्छति चेत् आज्ञा विच्छिन्नो भवति। उच्छृङ्खलः भूत्वा तत्र भोगविलासादिषु पतितो भवति चेत् अविवेकी, न जानाति अनेन किं भवति इति।
उत्तुंग अध्ययनार्थं प्रेषयामः, परन्तु अधोधो गच्छति सः, आत्मधर्मविहीनः भवति। अतः असकृत् चिन्तयन्ति पोषकाः। परिपालकः, आज्ञापरिपालकः योग्यः नास्ति तर्हि प्रेषणापेक्षया, विदेश अध्ययनापेक्षया अनध्ययनमेव वरम्। यतोहि स्वां स्वतः नियन्त्रितुं समर्थाः न सन्ति बालाः, अविवेकिनः, एवं बद्धाः अविवेकिनः, यत्र क्वापि आकृष्टाः भवन्ति, पतिताः भवन्ति। परन्तु अयं मुक्तः परिशुद्धात्मा यत्र क्वापि गच्छति चेदपि तत्कृते आकर्षणादिकं न भवति, विदेशेषु पतितो न भवति। विवेकानंद प्रभृतयः साधवः परिव्राजकाः देशविदेशादिकम् असकृत् अटनादिकं कृत्वा समागताः, तथापि एतेषाम् उपरि कोऽपि एकोऽपि कुप्रभावः नाभूत्। प्रत्युत एतेषां प्रभावेन ते तत्रत्याः जागृताः अभवन्, ते संस्कारिताः अभवन्। अतः एतेषां लेपः तत्र भवति, तल्लेपः एतेषु न भवति। जीवलोके एव, प्रकृतिमण्डले एव, प्रपञ्चे एव परिव्राजकानां, साधूनां, योग्यानां, विदुषां प्रभावः एव एतादृशः इति चेत् साक्षात् मुक्तात्मा एव भवति चेत् तदानीं का वा किं वा न भवितुमर्हति। सर्वं साधयितुं शक्तं, सर्वं साधयितुं शक्ताः इमे। तत्प्रभावः एतेषु न भवत्येव, प्रत्युत एतेषां प्रभावः तत्र भवति। अतः तदेव विस्तारयति अत्र, पश्यन्तु। पृथिव्यादीनि भूतानि परित्यज्य अशरीरः बहिः वर्तते, तेषाम् अन्तश्च भवति। कथम्? आनन्देन जक्षन् क्रीडन् रममाणः स्त्रीभिर्वा यानैर्वा भोगादिभिर्वा, परन्तु लेपः न भवति। सर्वैः सह भवति, तैः सम्पृक्तः न भवति। प्रत्युत तासां स्त्रीणां कृते सन्मार्गदर्शनं करोति। जोग् जीवति, उल्लासेन जीवति। तत् परिशुद्धात्मनः स्वरूपम् इत्यादि श्रुति सिद्ध स्वच्छंद वृत्तिषु, छंदः इच्छा, स्वस्य इच्छा, स्वेच्छानुगुणम् इत्यर्थः। स्वच्छंदो भवति, स्वस्मै यत्र इच्छा भवति तत्र गच्छति, परन्तु तादृशैः प्रभावितः न भवति। अचरं चरमेव च स्वभावतः अचरं चरञ्च देहित्वे। सूक्ष्मम् अतिसूक्ष्मं स्वभावरूपेण चरं नास्ति, न गच्छति कुत्रापि। देहविशिष्टो भवति चेत् चरमपि भवति, परन्तु देहेन एषः रतः सक्तः न भवति। अचरं चरमेव च सूक्ष्मत्वात् तत् अविज्ञेयम्। एवं सर्वशक्तियुक्तं एतत् सर्वज्ञं तत् आत्मतत्त्वम् अस्मिन्नेव क्षेत्रे वर्तमानमपि अत्रैव अस्ति, एतस्मिन् शरीरे एव वर्तते, तथापि अतिसूक्ष्मत्वात् अविज्ञेयं, पृथक्त्वेन रूपेण ज्ञेयं नास्ति। इदं शरीरमेव तत्, प्राणाः एव तत् जीवतत्त्वं, चित्तमेव जीवतत्त्वं,
बुद्धिरेव जीवतत्त्वं मन एव बुद्धि जीवतत्त्वम् इत्येवं रूपेण चिन्तयामः। परन्तु एतेभ्यः सर्वेभ्यः अपि स्थूलसूक्ष्मेभ्यः सर्वथा अतिरिक्तम् अतिसूक्ष्ममिदं तत्त्वम् अतिसूक्ष्मत्वादेव हेतोः एतेभ्यः भिन्नत्वेन रूपेण विज्ञेयं न भवति सूक्ष्मत्वात् तत् प्रत्यगात्मतत्त्वं पृथक्त्वेन रूपेण विज्ञेयं न अविज्ञेयम् सूक्ष्मत्वात् तद्देहात् पृथक्त्वेन विज्ञेयं न भवति कैः संसारिभिः संसारमण्डले विद्यमानैः अस्माभिः इदं तत्त्वम् एतस्मात् भिन्नम् इति अवगन्तुं शक्तं न भवति। वेदान्त अध्ययनकाले इदं भिन्नम् इति अवगच्छामः चेदपि पत्नी पुत्र दारा गृह आश्रमादि स्थित्यवसरे पुनः इदं शरीरमेव अहम् इति भानं। मम सैन् हस्ताङ्कनमभूत् अतः अयम् आश्रम विशेषः मम हस्ताङ्कनमभूत् अतः मम विवाहः अनया सहैव अभूत् अतः एषा एव मम पत्नी एषः एव मत्पुत्रः एतदेव मदीयम् ऐश्वर्यादिकं धनकनकादिकं परितः विद्यमानम् इति वारं वारं भ्रान्ताः भवामः। तत्र कारणम् अतिसूक्ष्मं पृथक्त्वेन रूपेण इदं जीवतत्त्वम् आत्मतत्त्वं प्रत्यगात्मतत्त्वम् अवगतमेव न भवति अवगतमिव भवति कदाचित् तदपि निरन्तरम् इदं सर्वथा भिन्नम् इत्याकारकम् आत्मज्ञान विशेषादिकं परमपुरुषस्य अनुग्रहेणैव केषाञ्चित् कृते संसार बंध विनिर्मुक्तानां कृते साक्षात्कृतं भवति। इदम् अत्यन्तं सूक्ष्मम् अवगतं न भवति परन्तु अवगन्तुं शक्यम्। अतः हे अर्जुन त्वमिदम् अतिसूक्ष्मम् एतेभ्यः सर्वेभ्यः भिन्नम् इति अवगच्छ। एते शत्रुरूपेण विद्यमानाः भवदीयाः भ्रातरः इत्यादयः सर्वेपि ते आत्मानः न ते सर्वेपि तत्तत् शरीरधारिणः। इदं राज्यमपि किमपि भवदर्थं विद्यमानम् इति मा चिन्तय। राज्यान्तर्भूतिः भवतां वा भवेत् अन्यस्मै वा भवेत् भवत्कृते भवति मया भोगविलासः अत्र प्राप्तव्यः। एते सर्वेपि सम्बन्धिनः येभिर्विना अहं राज्य सुखं कथं वा भोक्तुं शक्नोमि इत्यादि विचिन्तनादिकं सर्वथा अध्यात्मज्ञान रहितस्य चिन्तनमिदं बालिशं चिन्तनम्। एतेभ्यः सर्वेभ्यः भिन्नं तत् आत्मतत्त्वम् अतिसूक्ष्मं विज्ञातुं शक्तं न भवति। अहम् असकृत् त्वत्कृते युद्धक्षेत्रे अत्र उपदेशादिकं करोमि चेदपि अवगतं भवतीव भाति न अवगतम्। यतोहि तत् अतिसूक्ष्मम् अतिसूक्ष्मत्वात् एतेभ्यः संसारमण्डल अन्तर्गतेभ्यः शरीरेभ्यः भिन्नम् इति अवगतं न भवति अतिसूक्ष्मत्वात्। ये परं
विविच्य परामृश्य ज्ञातुं प्रभवन्ति तेषां कृते अति समीपे वर्तते। ये परं ज्ञातुं न समर्थाः न मम शरणम् आगताः माम् अवगन्तुं तत्तादृशानां कृते ज्ञानविकासः एव न भवति। अतः तेषां कृते तत् स्वात्मतत्त्वमपि अतिदूरस्थं दूरस्थम् अन्तिके च तत् परिशुद्धात्मस्वरूपम् अमानित्वाद्युक्तगुणरहितानां कृते अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिः आर्जवम् इत्यादि ये आत्म अध्यात्म उपयुक्ताः गुणविशेषाः प्रोक्ताः तद्गुणरहितानां कृते दूरस्थम्। ये तु दम्भाहङ्कारादि विशिष्टाः तेषां कृते तु अतिदूरस्थम् इत्यर्थः। येषां सविधे अमानित्वादिकम् आत्मगुणादिकं परिपुष्टरूपेण वर्तते तेषां कृते सर्वं ज्ञातं भवति। अत्यधिकम् अतिसूक्ष्ममपि राकेट् सैन्स् अपि अवगन्तुं समर्थाः भवन्ति। क्लेशे एव न भवति तेषाम्। अतिसूक्ष्ममपि अतः वदन्ति विपरीतगुणानां पुंसां स्वदेहे वर्तमानमपि अतिदूरस्थम् अमानित्वादिगुणोपैतानां कृते तदेव अतिसूक्ष्मतत्त्वम् आत्मतत्त्वम् अन्तिके वर्तते, अतिसमीपे वर्तते, सर्वं साक्षात्कृतं भवति तेषां कृते। स्वात्मानमपि एते सम्यक् अवगच्छन्ति इत्यर्थः। बहिरन्तश्च भूतानामचरञ्चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत्। श्रीमते रामानुजाय नमः।